शदार्थामतिरिक्तमीमांसाम् उपमेयोपमालङ्कारः अथ उपमेयोपमानरूप्यते। उपमा अलङ्कारानन्तरम् उपमेयोपमालङ्कारं विचारयति। उपमानोपमेयत्वं द्वयोः पर्यायतो यदि उपमेयोपमासा स्यात् विविधेषा प्रकीर्तिता। यत्र द्वयोः यदि द्वयोः इत्यनेन वस्तुनोः इत्यर्थः तर्हि उपमान उपमेययोः इति अस्माभिः अर्थः क्रियते। द्वयोः पर्यायतः उपमानोपमेयत्वं द्वयोः वस्तुनोः पर्यायक्रमेण यदि उपमान उपमेयत्वं स्यात् तर्हि उपमेयोपमालङ्कारः इति केवलं प्रथमपूर्वार्धः अत्र लक्षणं भवति। उत्तरार्धे तावत् केवलम् उपमेयोपमा इति तस्य नाम अलङ्कारस्य नाम उच्यते। अनन्तरं भेदः अपि उच्यते, द्विविधेषा प्रकीर्तिता। एषा उपमेयोपमा द्विविधा वर्तते। यदि द्वयोः यद्वर्ण्यते सा उपमेयोपमा इत्युच्यते तदा तुल्ययोगितायाम् अधिव्याप्तिः। केवलम् अत्र लक्षणे द्वयोः यद्वर्ण्यते सा उपमेयोपमा तावत् मात्रमस्ति। पर्यायेन नास्ति, उपमानोपमेयत्वं नास्ति। द्वयोः किञ्चित् वर्णनं क्रियते चेत् तत्र उपमेयोपमा इति एतावता यदि स्यात्। तथा च अत्र उपमानोपमेयत्वम् इति दलस्य किं प्रयोजनम्, एवं पर्यायतः इति दलस्य किं प्रयोजनम् इति दलप्रयोजनम् आरभ्यते। तदानीं कुत्र अधिव्याप्तिः? तुल्ययोगितायाम् अधिव्याप्तिः। तुल्ययोगितालङ्कारे किं भवेत्? द्वयोः अपि धर्मान्वयः भवति। तुल्ययोगितालङ्कारे वन्यानाम् इतरेषां वा धर्मैक्यं तुल्ययोगिता। तर्हि वन्यानाम् अथवा इतरेषां धर्मैक्यं यदि स्यात् तर्हि तुल्ययोगिता इत्यलङ्कारस्य लक्षणं। तत्र अधिव्याप्तं स्यात्। जनस्य तस्मिन् समये विगाढे बभूवतुः द्वौ सविशेषकान्तौ। तस्मिन् समये विगाढे जनस्य तस्मिन् समये सविशेषकान्तौ द्वौ बभूवतुः। तादृशविगाढः अतीव अन्धकारः आसीत्। तस्मिन् समये सविशेषकान्तौ विशिष्टकान्तियुक्तौ द्वौ आस्तां। कौ द्वौ? तापापनोदक्षमपादसेवौ। जनानां तापस्य अपनोदने सामर्थ्ययुक्तपादयुक्तौ। कौ तौ? उदयस्थः नृपतिः शशी च। उदयस्थः राज्यं प्राप्तः पट्टाभिषिक्तः नृपः एवं उदयकालीनः चन्द्रः। एतौ द्वावपि अत्र तापापनोदक्षमपादसेवौ इति उच्यते। पश्यतु, द्वयोः अत्र किञ्चित् वर्णितमस्ति। किं वर्णितमस्ति? तापापनोदक्षमपादसेवनत्वं द्वयोः अपि वर्तते। चन्द्रस्यापि तापापनोदक्षमत्वमस्ति, नृपस्यापि। तर्हि द्वयोः यद्वर्ण्यते सा उपमेयोपमा इति उच्यते चेत् तुल्ययोगितालङ्कारे अधिव्याप्तिः स्यात् इति कृत्वा यदि द्वयोः अत्र द्वयोः नृपशशिनोः दोषः अस्ति। द्वयोः नृपशशिनोः युगपत् एकधर्मान्वयवर्णनात्। अतः पर्यायेन इत्युक्तं। तथा च पर्यायेन इति कथनेन पर्यायः इत्युक्ते युगपत् न भवेत्। प्रथमम् अस्य तत् तस्य इदम् इति पर्यायः क्रमः अपेक्षते। पर्यायेन इत्युक्तं। तथापि तर्हि पर्यायेन यदि उच्यते तर्हि अत्र जनस्य तस्मिन् समये विगाढे इति श्लोके तावत् तुल्ययोगितालङ्कारे अधिव्याप्तिः न स्यात्। परन्तु अन्यत्र अधिव्याप्तिः भवति। तस्य द्विपानाम् अदवादिसेकात् कुराभिघाताच्च तुरङ्गमानाम्। तस्य नृपस्य द्विपानाम् अदवादिसेकात्। प्रथमं तावत् द्विपाः गच्छन्ति, गजाः गच्छन्ति, गजसैन्यं वर्तते। तेषां गजानां मदजलेन किं भवति? रेणुस्प्रभेदे पथि पङ्कभावं। रेणवः पङ्कीभूताः, मार्गे विद्यमानरेणवः पङ्करूपं प्राप्ताः। एवं तत्र सैन्यस्य गजसैन्यस्य प्रथमं गमनं। पृष्ठतः एव
तुरंगमानां गमनं वर्तते, अश्वानां गमनम् अस्ति, तर्हि पुराभिघाताच्च तुरंगमानाम् अश्वानां गमनं वर्तते, तेषां पादघातेन पुर आघातेन यत् यः पङ्कः वर्तते, नाम यः रेणुः पङ्कीभावं प्राप्तः स एव पङ्कोऽपि रेणुत्वमियाय भूयः पुनः रेणुत्वं प्राप। पश्यतु अत्र द्वयोः रेणुपङ्कयोः पर्यायेन कथनमस्ति वा न वा? नाम रेणुः पङ्कः जातः, पङ्कः रेणुः प्राप्तः, रेणुत्वं प्राप्तः, तर्हि पर्यायतः इति कथनेनापि अत्र अन्यत्र अधिव्याप्तिः भवति। तथा च द्वयोः पर्यायतो यदि वर्णनं तत्र उपमेयोपमा इति कथनेनापि दोषनिवृत्तिः न भवति। अतः तत्र रेणुपङ्कयोः पर्यायेन पङ्करेणुभाववर्णनात् अतः उपमानोपमेयत्वम् इत्युक्तम्। तर्हि पर्यायेन इति दलस्यापि प्रयोजनं किञ्चित् अस्ति। पर्यायेन इति पदेन तुल्योगितालङ्कारे अधिव्याप्तिः निवृत्ता, परन्तु रेणुः प्रभेदे प्रतिपङ्कभावम् इति परस्परोपमायां तावत् किं जातम्, अधिव्याप्तिः वर्तते इति कृत्वा तत्रापि दोष अधिव्याप्तिरूपदोषस्य दूरीकरणार्थम् उपमानोपमेयत्वम् इति दलम् अपेक्षितमस्ति। तथा च यत्र द्वयोः पर्यायतः पर्यायेन उपमानोपमेयत्वं वर्ण्यते तत्र उपमेयोपमा इति भवति। द्वयोः यत् उपमानोपमेयत्वं वर्ण्यते सा उपमेयोपमा इत्युक्तेपि अस्तु पर्यायेन त्यज्यताम्, उपमानोपमेयत्वम् आगतं खलु। द्वयोः उपमानोपमेयत्वं यदि स्यात् तत्र किम् अत्र उपमेयोपमालङ्कारः भवतु। एवं यदि उच्यते तदानीमपि विष्टं प्रयाणं च बहु दोषः अस्ति। प्रयाणं विष्टं प्रयाणं च वियोगवेदना विदून नारीकम् अभूत् समं तदा इत्युभयविश्रान्त सादृश्यायाम् उपमायाम् अधिव्याप्तिः। उपमानोपमेयत्वं वर्तते, पर्यायेन नास्ति। उभयविश्रान्त सादृश्योपमा इति उच्यते। यतः समम् इति उक्तं विष्टं प्रयाणं च। विष्टं नाम प्रातःकालः एवं प्रयाणं यात्रा। एतदुभयमपि वियोगवेदना नारीकम्। वियोगवेदना वियोगवेदना विदून नारीकम्। वियोगरूपवेदनया विदूना या नारी तादृश नारीयुक्तं वर्तते विष्टम् एवं प्रयाणं च। एवं कथनेन एतादृशस्थले उपमानोपमेयत्वमस्ति। नाम विष्टस्यापि प्रयाणस्यापि उपमानत्वं च वर्तते, उपमेयत्वं च अस्ति। तर्हि द्वयोः उपमानोपमेयत्वं मन्यते चेत् उपमेयोपमा इति कथनेनापि कुत्रचित् दोषः आगच्छति। तर्हि पूर्वपक्षिणा पृच्छते भोः तत्र उभयोरपि सादृश्याश्रयत्वरूपस्य उपमेयत्वस्यैव प्रतिपादनमस्ति, न सादृश्यप्रतियोगित्वरूपस्य उपमानत्वस्य, अतः नादिव्याप्तिः इति न च वाच्यम्। भोः अत्र तु समानमस्ति इत्येव खलु उक्तम्। तर्हि अत्र उपमेयत्वस्यैव प्रतिपादनमस्ति। उपमेयमस्ति तावदेव, उभयमपि उपमेयरूपेण वर्तते, उपमानं किञ्चित् नास्ति। अत्र सादृश्य प्रतियोगित्वरूपस्य एतत् तदिव अस्ति इति उच्यते चेदेव तद् यद्भवति तत् उपमानम् इति उच्यते, सादृश्य प्रतियोगी। अत्र तु विष्टं प्रयाणमिव इति पदं वा प्रयाणं विष्टमिव इति वा उपमानं तत्र न निर्दिष्टम्। तर्हि सादृश्य प्रतियोगी रूपं यद् उपमानं तत्तु नास्ति, केवलम् उपमेयमेव वर्तते उभयमपि। अतः अत्र अधिव्याप्ति नाम शङ्का एव न कार्या इति प्रश्ने तथा न मुखतः प्रतिपादनाभावेपि तयोः परस्परम् उपमानत्वस्य अर्थात् प्रतीतेः। भोः मुखतः नोक्तं कविना श्लोके तावत् विष्टं प्रयाणमिव इति नोक्तं, परन्तु अर्थात् लभ्यते। अर्थात् विष्टं प्रयाणञ्च समं वर्तते इति कथनस्य कः अभिप्रायः? विष्टं प्रयाणमिव वर्तते, प्रयाणं विष्टमिव वर्तते इत्येव अर्थः। अतः अत्र अधिव्याप्तिशङ्का अवश्यं कर्तुं शक्या। तर्हि अग्रे उच्यते सिद्धान्तिना न हि उपमानोपमेयत्वं यत्र वाच्यम् इति
लक्षणे विवक्षितं न हि विवक्षितं त्वया तावत् लक्षणे उपमानोपमेयत्वं वाच्यं स्यादिति उक्तं वा वाच्यम् इति वक्तव्यं चेत् तर्हि दुष्टमिव प्रयाणम् इति भवितव्यं परन्तु त्वया तु लक्षणे वाच्यं भवेत् इति नोक्तं तत्र न विवक्षितं यतः व्यङ्ग्योपमेयोपमासङ्ग्रह अभावप्रसङ्गात् एवं यदि वाच्यम् इति उच्यते तर्हि व्यङ्ग्य उपमेयोपमालङ्कारस्य तत्र सङ्ग्रहः कर्तुं न शक्यते उपमेयोपमाध्वनिः इति उपमेयोपमालङ्कारध्वनेः अपि इदं लक्षणं भवतु इति कृत्वा त्वया तथा उक्तमस्ति अतः वाच्यमेव स्यात् इति नियमो नास्ति अतः पर्यायेन इत्युक्तम् तस्मात् अत्र एतादृश दोष अधिव्याप्तिरूप दोष निवृत्त्यर्थं पर्यायेन इति पदम् अपेक्षितमस्ति एवमपि एवम् उच्यते चेदपि भणितिरिव मतिः मतिरिव चेष्टा इत्यादि रसनोपमायां मतिचेष्टयोः पर्यायभेदेन उपमानत्वस्य उपमेयत्वस्य सत्त्वेन अधिव्याप्तिपरिहाराय इदं तु लक्षणे नोक्तमस्ति परन्तु लक्षणस्य परिष्कारः क्रियते प्राचीने पर्यायेन इति उक्तमस्ति तावदेव पर्यायेन इत्यस्य कः अर्थः व्यत्ययेन भवेत् क्रमेण स्यात् अस्य तत् नाम एतस्य उपमेयत्वम् अन्यस्य उपमानत्वं तस्य उपमेयत्वम् अनन्तरम् अस्यापि उपमानत्वम् इति क्रमेण स्यात् इति अर्थः भवति एवं सम्पूर्णलक्षणमपि पश्यतु इदानीं रसनोपमा उदाहृता भणितिरिव मतिः मतिरिव चेष्टा भणितिरिव मतिः मतिरिव चेष्टा अत्र भणितिरिव मतिः इत्यत्र द्वयोः वस्तुनोः अस्ति वा न वा मतिरिव चेष्टा इत्यत्र द्वे वस्तूनि वर्तेते इदानीं द्वयोः अपि वस्तुनोः उपमानत्वम् उपमेयत्वं च अस्ति वा न वा भणितिरिव मतिः इत्यत्र मतेः उपमेयत्वम् अस्ति मतिरिव चेष्टा इत्युक्ते चेष्टायाः उपमेयत्वं च अस्ति एवं मतेः उपमानत्वं च अस्ति मतिरिव चेष्टा इत्यत्र मतेः उपमानत्वं च अस्ति तर्हि द्वयोः अपि उपमानत्वमपि वर्तते उपमेयत्वमपि वर्तते इति कृत्वा पर्यायेनापि अस्ति तत्र पर्यायेनापि नास्ति यतः भणितिरिव मतिः इत्यत्र अनन्तरं मतिरिव चेष्टा इति तर्हि प्रथमं तावत् उपमेयत्वं प्राप्ता मतिः द्वितीयं मतिरिव चेष्टा इति उपमानत्वं प्राप्ता अतः पर्यायेनापि अस्ति इति कृत्वा रसनोपमायाम् अस्य लक्षणस्य समग्रस्यापि लक्षणस्य उपमानोपमेयत्वं पर्याय द्वयोः पर्यायतो यदि लक्षणम् उक्तं तद् लक्षणम् अत्र अन्वितं भवेत् अतः अधिव्याप्तिः दोषः पुनः अवश्यं स्यात् इति सन्देहः नाम दोषस्य निवारणाय अत्र परिष्कारः क्रियते भोः अत्र तावत् एवम् अर्थः कर्तव्यः पर्यायेन इति उक्तं तत्र कथम् अर्थः कर्तव्यः इत्युक्ते एकस्मिन् पर्याये यं प्रति उपमानत्वं तं प्रत्येव पर्यायान्तरे उपमेयत्वं विवक्षणीयम् एकस्मिन् पर्याये इदानीं यम् उपमेयं स्वीकृत्य उपमानम् उच्यते अथवा उपमानं स्वीकृत्य उपमेयत्वम् उच्यते तदेव वस्तु स्वीकृत्य पुनः अस्य उपमानत्वमेव वक्तव्यम् उपमेयं किञ्चित् स्वीक्रियते चन्द्रः उपमानं मुखं तावत् उपमेयं चन्द्र इव मुखं शोभते इदानीं चन्द्रः उपमानभूतः चन्द्र इव मुखं शोभते इति उक्तं तर्हि उपमेयत्वं मुखस्य कथं प्राप्तं चन्द्रं निमित्तीकृतं चन्द्रम् उपमानं कृत्वा चन्द्रः इव इदं मुखं पुनः तदेव मुखं तदेव चन्द्रं स्वीकृत्य मुखस्य उपमानत्वं वक्तव्यम् त्वया किं क्रियते मुखमिव अम्बुजम् इति उच्यते तथा मास्तु चन्द्र इव मुखम् इति उक्त्वा मुखमिव चन्द्रः इति वक्तव्यं न तु मुखमिव अम्बुजम् इति वक्तव्यम् एवमिति उच्यते तर्हि रसोपमा भवति मया पर्यायेन इत्युक्तं पर्यायेन इति शब्दस्य कः अर्थः विवक्षितः इत्युक्ते यस्मिन् नाम एकस्मिन् पर्याये यं प्रति उपमानत्वम् इदानीं चन्द्र इव मुखम् इत्यत्र चन्द्रः कस्य उपमानभूतः मुखस्य खलु
तर्हि यं प्रति उपमानत्वं तं प्रत्येव पर्यायान्तरे उपमेयत्वं तर्हि तदेव मुखं स्वीकृत्य चन्द्रस्य उपमेयत्वमपि वक्तव्यम् तदानीमेव पर्यायेन कथनम् इति अर्थः अस्माभिः अत्र स्वीक्रियते इति किञ्चित् परिष्कारः क्रियते अतः किं जातम् इदानीं बहुत्र दोषः आगतः परन्तु इदं लक्षणं कस्य प्राचीनः तेषाम् इत्युक्ते प्राचीनानां लक्षणम् उच्यते उपमेयमालङ्कारस्य लक्षणं प्राचीनैः एवम् उक्तम् इति अस्तु मुख इव चन्द्रः इति उच्यते प्रतिमालङ्कारे मुखं चन्द्रः इत्युक्ते सिद्धः चन्द्रः तदस्ति खलु तद् अस्माभिः पूर्वमेव पठितं खलु प्रदीपालङ्कारे प्रदीम् उपमानस्य उपमेयत्वं तत्र अस्माभिः इदानीं चिन्ता न कार्या कुतः उपमेयमालङ्कारः एवमेव भवति खलु उपमेयमालङ्कारस्य लक्षणं किम् उक्तम् उपमानस्य उपमेयत्वम् उपमेयस्य उपमानत्वं उभयमपि वक्तव्यम् तर्हि उपमेयमालङ्कारः नाम कः इत्युक्ते उपमालङ्कारः एवं प्रदीपालङ्कारश्च उपमा प्रदीपयोः मेलनमेव उपमेयमालङ्कारः भवति अतः तत्र दोषो नास्ति इदमेव लक्षणमस्ति तस्य अलङ्कारस्य इदमेव लक्षणं मम दण्डः तु ताडनं तावत् दोषः इति उच्यते परन्तु पोलिस् जनानां ताडनमेव स्वरूपमस्ति तेषां हस्ते तावत् एकः दण्डकाष्ठं वर्तते एव तर्हि हिंसादायकः अयं भवति इति कृत्वा किम् अन्तः सः पादनीयो वा तस्य स्वधर्मो जातः सः यदि अहं न ताडयामि वदेत् तदानीमेव दोषः तर्हि यदा लक्षणं जातं तस्य स्वरूपमेव जातं तर्हि तत्र दोषो नास्ति तथा च अत्र सर्वविधदोषाणां निवृत्तिः कृता वर्तते प्राचीनैः एवम् उक्त्वा विविधेषा इत्युक्तं विविधेषा प्रकेत्यता इति उक्तं खलु तत्र उच्यते वैविध्यं धर्मस्य साधारण्य वस्तुप्रतिवस्तुभावाभ्यां धर्मस्य साधारण्येन एवं वस्तुप्रतिवस्तुभावेन च इयम् उपमेयोपमा अथवा अयम् अलङ्कारः द्विविधः वर्तते सुगन्धिनैनानन्दि मदिरामदपाटलम् अम्भोजमिव ते वक्त्रं तद्वक्त्रमिव पङ्कजम् अम्भोजमिव ते वक्त्रं पद्ममिव तव मुखमस्ति अनन्तरं तद्वक्त्रमिव पङ्कजम् तव मुखमिव पङ्कजं वर्तते पद्ममस्ति पर्यायेन द्वयोः उपमानमेतुमागतं वा न वा परन्तु तत्र धर्मः कथं वर्तते इत्युक्ते साधारण्ये नाम सुगन्धी नयनानन्दी मदिरामदपाटलम् इदं यद् विशेषणं दत्तम् इदम् उभयसामान्यं वर्तते नाम पद्मस्यापि सुगन्धित्वं वर्तते नयनानन्दित्वमस्ति मदिरामदपाटलत्वमस्ति एवं नयनस्यापि तर्हि पद्मस्यापि इदं त्रयं विशिष्टं भवेत् विशेषणं भवेत् एवं नयनमपि एतत्त्रयं विशिष्टं भवितुमर्हति इति कृत्वा अतः धर्मस्य साधारण्यं स्वीकृत्य उपमेयोपमालङ्कारः इति उच्यते द्वितीयम् उच्यते वस्तुप्रतिवस्तुभावेन वस्तुप्रतिवस्तुभावो नाम कः बिम्बप्रतिबिम्बभावे तावत् अस्माभिः वस्तुतः भिन्नयोः उपमानोपमेयधर्मयोः परस्परसादृश्यात् अभिन्नयोः इति तत्र वस्तुतः भिन्नत्वम् उच्यते धर्मे भिन्नत्वम् उच्यते तदनन्तरं तत्र विद्यमान परस्पर किञ्चित् सादृश्यं स्वीकृत्य अभिन्नत्वं परिकल्प्य उपमानोपमेयत्वम् उच्यते चेत् बिम्बप्रतिबिम्बभावः इति तत्र व्यवहारः वस्तुप्रतिवस्तुभावः इत्यत्र किं भवति इत्युक्ते धर्मयोः भेदः तु भवति धर्मयोः परन्तु तत्र परस्परसादृश्यं भवति वा न वा अन्यो विषयः कविना किञ्चित् सादृश्यम् उच्यते तद् कल्प्यते वा उच्यते वा नाम स्वतःसिद्धस्य कथनं भवति वा अथवा पुनः किञ्चित् कल्प्यते वा अन्यो विषयः परन्तु कविना एव धर्मः उच्यते तथा धर्मः यत्र प्रतिपाद्यते तादृशधर्मेण तादृशधर्मयुक्तौ यदि तौ धर्मौ स्याताम् तदानीं वस्तुप्रतिवस्तुभावः इति उच्यते किञ्चित् अहम् उदाहरणार्थम् इदं वदामि
मोदी एवं जयललिता उभावपि समानौ। मोदी इव जयललिता समानौ मास्तु, मोदी इव जयललिता अथवा जयललिता इव मोदी। धर्मः कः? मया किञ्चित् उच्यते। धर्मः कः इत्युक्ते सः तावत् पत्र भोजनपात्रयुक्तः। इयं तावत् पत्रयुक्ता इति किञ्चित् धर्मः उच्यते। इदानीं पुनः सर् अस्तु नाम यद्यपि पत्रभाजनम् उच्यते अत्र तु पत्रमस्ति इति, परन्तु भिन्नमस्ति खलु। तत्र तु पत्ररूपेण भाजनमस्ति, तत्र किञ्चित् अन्नं परिवेषणं कृत्वा खादितुं शक्यते। अत्र तावत् एवं सिम्बल् वर्तते पत्रम् इति, तर्हि अस्य प्रयोजनं नास्ति खलु अस्य पत्रस्य इति प्रश्नः स्यात्। पुनः किं क्रियते, ओहो तैरपि एवं किं नरेन्द्रमोदी महाशयैः अपि तत्र पत्रद्वयं संस्थाप्य खाद्यते। केवलम् एकं पत्रं न स्वीकरोति, एकं पत्रं प्रधानतया अन्यं पत्रं एकः स्थापयति, किमपि क्रियतां मनसि क्रियतां। तर्हि पत्रद्वयविशिष्टः सः, इयमपि पत्रद्वयविशिष्टा। तर्हि द्वित्वं किञ्चित् सामान्यतया तत्र न ज्ञायते। पत्रम् इत्युक्ते कदाचित् हरितवर्णं भवति इत्येव, तत्र अत्र विद्यमानं पत्रं तावत् अन्यादृशं। भोजनार्थं यत् पत्रमस्ति तत्तु किं कदलीफलस्य पत्रं, तत्तु अन्यादृशं। परन्तु पत्रे किञ्चित् मया एव किञ्चित् धर्मः कल्प्यते, द्वित्वरूपं। तर्हि सोऽपि पत्रद्वयं स्वीकृत्य खादति, इयमपि पत्रद्वयविशिष्टा वर्तते। तर्हि पत्रस्य किञ्चित् विशेषणं दीयते द्वित्वम् इति। तर्हि द्वि नाम पत्रद्वयं, तर्हि द्वित्वयुक्तं पत्रम्, द्वित्वयुक्तं पत्रं। पत्रयुक्तः भवति मोदी, एवं पत्रयुक्ता भवति जयललिता इति कृत्वा जयललितावत् मोदी महाशयः वर्तते। यदि एवं वदामि तदानीम् अत्र वस्तुप्रतिवस्तुभावः इति स्वीक्रियते। कुतः इत्युक्ते द्वयोः अत्र मया उपमा वक्तव्या, तयोः धर्मः मया उक्तः, अयं तु पत्रभाजनयुक्तः, सा तु पत्रयुक्ता। तर्हि भेदः तु दृश्यते। यतः अत्र विद्यमानपत्रं तावत् केवलं तस्यापि उपयोगो नास्ति, केवलं सिम्बल् रूपेण नाम चिह्नं वर्तते, तत्र तु भाजनमस्ति इति कृत्वा भेदः तु अवश्यं दृश्यते। किन्तु तत्पत्रं तावत् तादृशभोजनपात्रं तावत् कदलीफलनिर्मितं, कदलीपत्रनिर्मितम्, अत्र तु तथा नास्ति। एवं भेदः अस्ति, परन्तु किम् उच्यते, द्वित्वम् इति किञ्चित् धर्मः अत्र स्थाप्यते। तत् किं वा भवतु, तत्पत्रं चिह्नरूपं भवतु, अत्र तु भोजनरूपं भवतु, कदलीफलं भवतु, कदलीपत्रं भवतु, तत्र तु अन्यत् पत्रं भवतु, परन्तु द्वित्वसङ्ख्या तावत् उभयोः पत्रयोः समानम्। तर्हि द्वित्वसङ्ख्या तत्र तु यद्यपि पत्राणि बहूनि भवन्ति, परन्तु तत्र एवं तत्र चिह्ने तावत् पत्रद्वयमेव निक्षिप्तमस्ति, तेनापि पत्रद्वयं संस्थाप्य खाद्यते इति यदि स्यात् तर्हि द्वित्वसङ्ख्याविशिष्टपत्रयुक्ता जयललिता तद्वदस्ति अयं मोदी महाशयः इति यदि एवं वदामि तर्हि तत्र वस्तुप्रतिवस्तुभावः। इदानीं सच्छायां भोजवदनाः सच्छाय वदनाम्बुजाः वाप्योऽङ्गना इवा भान्ति यत्र वाप्य इवाङ्गनाः इति श्लोके वाप्यः अङ्गनाः इव आभान्ति, वाप्यः जलाशयाः स्त्रियः इव शोभन्ते। एवमेव वाप्यः अङ्गनाः इव, यत्र वाप्य इव अङ्गनाः, जलाशयाः इव स्त्रियः शोभन्ते। जलाशयाः स्त्रियः इव शोभन्ते, स्त्रियः जलाशयाः इव शोभन्ते इति
परस्परं पर्यायेन उपमानत्वम् उपमेयत्वं च वर्णितम्। भवतु कथं वापीनाम् एवं स्त्रीणामपि सम्बन्धः भवेत्, कथं साम्यं वक्तुं शक्यते इत्युक्ते सच्छायां भोजवदनाः सच्छाय वदनाम्बुजाः। वदन अम्बुजम् अम्बुजवदनम्। जलाशयेषु अम्बुजानि भवन्ति। अम्बुजानि कथं भवन्ति? नारीमुखवत् वर्तन्ते। एवं नारीणां विषये तावत् मुखानि भवन्ति। मुखानि कथं वर्तन्ते? अम्बुजवत् पद्मवत् मुखानि वर्तन्ते। तर्हि पश्यतु, धर्मः तु उक्तः, वाप्यः अङ्गनाः इव अङ्गनाः वाप्य इव, परन्तु धर्मः कः उक्तः? वापीपक्षे तावत् अम्बुजं, स्त्रीणां पक्षे तावत् मुखम्। तर्हि धर्मः भिन्नः वर्तते इति कृत्वा, यद्यपि मुखपद्मयोः अस्माभिः किञ्चित् धर्मः परस्परसादृश्यमस्ति इति कृत्वा वक्तुं शक्यते, परन्तु कविना किम् उक्तं? सच्छाय इति एकं विशेषणं दत्तमस्ति। सच्छाय, सच्छाय नाम अतीव सौन्दर्ययुक्तं। तर्हि अत्यधिकसौन्दर्ययुक्त अम्भोजमिव वदनं यासां ताः सच्छायाम्भोजवदनाः। एवमेव सच्छाय वदन अम्बुजाः एवमस्ति। तथा च एतादृशक्रमेण उभयोः अपि एतादृशम् उभयोः अपि धर्मयोः अत्र वाप्योऽङ्गना इवा भान्ति यत्र वाप्य इवाङ्गनाः इत्यत्र उभयोः नाम उभयोः अपि धर्मिणोः अम्भोजवदनत्व वदनाम्बुजत्व धर्मयोः किञ्चित् वैशिष्ट्यम् उक्तं, विशेषणं दत्तमस्ति सच्छाय इति। अतः अत्र वस्तुप्रतिवस्तुभावः इति उच्यते। एतादृशक्रमेण प्राचीनैः उपमेयमालङ्कारः निरूपितः वर्तते इति क्रमेण उदाहरणे इति एतावत्पर्यन्तं प्राचीनानां पक्षः उक्तः। अत्रेदं विचार्यते। इदानीं विचारः प्रारभ्यते। लक्षणस्य तद्गुणायुगपदन्विषितेन तावत् इति प्राक् उदाहृतायां युगपत् उपमेयोपमायाम् अव्याप्तिः। अधिव्याप्तिदोषः एव भवद्भिः दूरीकृतः। इदानीम् अव्याप्तिर्नाम दोषः वर्तते इति आरभ्यते अयं विषयः श्वः। शेखरमाद्यं सकं परं ज्योतिः विदनोमि प्रविषयां सिद्धार्थान्